तस्मात् विराजयत विराजो पुरुषः सजातो अचरिष्यत तस्माद्वामि मधोत्रः यत्पुरुषेण देवायज्ञमदन्वता वसन्तो अस्यास्य राज्यम् वैश्वायज्ञस्यरद्वयः देवायज्ञम् तन्वानाः अवज्ञम् पुरुषम् पशुम् यज्ञम् वैश्वेन पुरुषम् जातमग्रतः ओम तच्चयोरारुणीमहे गातुम् यज्ञाय गातुम् यज्ञपदये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु रेषजम् तन्नो अस्मद्विमदेः तञ्चतुष्पदे पूर्वचरित एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ अस्माकं अस्य कर्नाटकजनानां क्षेम स्थैर्य धैर्य विजय अभिवृद्ध्यर्थम् अस्य कृषि क्षेत्रे वाणिज्य क्षेत्रे व्यापार क्षेत्रे विद्या क्षेत्रे उत्तरोत्तर अभिवृद्ध्यर्थम् आदिशक्त्यात्मक अस्मिन् राजकीय क्षेत्रे दिने दिने उत्तरोत्तर अभिवृद्ध्यर्थम् आदिशक्त्यात्मक राजराजेश्वरी श्री चामुंडेश्वरी देविनः कृपा आशीर्वाद सदाकाल प्राप्त्यर्थं सर्वे जनाः सुखिनो भवन्तु। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम वृषभाय नमः नंदिकेश्वराय नमः। जय हर नमः पार्वतीपतये। सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु। हिरण्यभाद्रुम्बदोः पूर्णं ददातु मदव्यासानीति एकदा ब्रह्मणो एकदैव यजमानायुस्तेजो दधाति। जय इंदिरारमण गोविंद गोविंद। ಸ್ವಲ್ಪ ಸೈಡು ಸ್ವಲ್ಪ ವೈಡ್ ಆಗಿ ದಿವ್ಯ ಭಸ್ಮಂ ಪರಿಕಲ್ಪಯಾಮಿ ಗಂಧದ್ವಾರಾಂ ನಿರಾದುಷ್ಟಾಂ ನಿತ್ಯಪುಷ್ಪ ಕರಿಸ್ ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रीनन्दिकेश्वर स्वामी देवताभ्यो महागन्धं समर्पयामि पुष्पं समर्पयामि अक्षतां समर्पयामि मङ्गलद्रव्यपूजां समर्पयामि। ओम वृषभाय नमः नन्दिकेश्वराय नमः महाकालाय नमः शिववाय नमः अभयंकराय नमः वृषभवाहनाय नमः श्री पार्वती परमेश्वर स्वरूपिण्यात्मिकायाः नन्दिध्वजस्वामिने नमो नमः। समस्त मंगलद्रव्यपूजां समर्पयामि। ओम भवाय देवाय नमः ओम सर्वाय देवाय नमः ओम पशुपते देवाय नमः ओम सर्वस्याप्ति सर्वस्थिति सर्वमेव तेनाः सर्वं जयति जयति जयति। बोलो श्री चामुंडेश्वरी माता की। बोलो श्री चामुंडेश्वरी माता की। हिरण्यवर्णामृणीं सुवर्णरजतस्रदां चन्द्रामृण्मयीं चन्द्रातवेदो महाजातवेदो लक्ष्मीर्नमकामीः यस्यामिरण्यं येयं कामस्सम्मुरुषानहम् मध्यास्विनाथ प्रबोधिनी प्रियं देवीमुपक्वये श्रीमादेवी सुरदा तां सौत्पितामृण्य प्राकारामार्द्राङ्गलम्बीं तर्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम्
ಸ್ವಲ್ಪ ಪೊಲೀಸ್ ಅವರು ಡಿಸ್ಪರ್ಸ್ ಆಗಬೇಕು. ತಾವು ಸ್ವಲ್ಪ ಇವತ್ತು ತಾಯಿ ಚಾಮುಂಡೇಶ್ವರಿ ಅಡ್ಡ ಬರ್ಬೇಡ್ರಣ ಒಂಚೂರು. ಸರ್ ಸರ್ ಒಂದು ಫೋಟೋ ತಗೊಳ್ತೀವಿ ಸೈಡ್ ಸರ್. ಸರ್ ಸರ್ ಒಂಚೂರು ಸೈಡು. ಸರ್ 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 ಇಲಾಖೆ ಪ್ರಪಂಚಕ್ಕೆ ಹೋಗ್ತದೆ. ಏನ್ ತೆಗಿತಾರೆ ನೋಡಿ ಆನಂದ ಪಡ್ರಿ. ಅಲ್ಲ ಸರ್ ನೀವು ಯಾಕಂಗ ನೋಡ್ರಿ ಚಪ್ಪಾಳೆ ಬದಲು ನಮಸ್ಕಾರನ ಹಾಕಿ ಬರೀ ವಿಡಿಯೋ ಮಾಡೋದಲ್ಲ.